हनुमत् अष्टोत्तरशतनामावलिः। ॐ अक्षघ्राय नमः। ॐ रामदूताय नमः। ॐ साकिनी जीवहारकाय नमः। ॐ बुबुकारहतारातये नमः। ॐ गर्वपर्वतप्रमर्दनाय नमः। ॐ हेतवे नमः। ॐ अहेतवे नमः। ॐ प्रांसवे नमः। ॐ विश्वभर्त्रे नमः। ॐ जगद्गुरुवे नमः। ॐ जगन्नेत्रे नमः। ॐ जगन्नाथाय नमः। ॐ जगदीशाय नमः। ॐ जनेश्वराय नमः। ॐ जगद्धिताय नमः। ॐ हरये नमः। ॐ श्रीशाय नमः। ॐ गरुडस्मयभञ्जनाय नमः। ॐ पार्थध्वजाय नमः। ॐ वायुपुत्राय नमः। ॐ अमितपुच्छाय नमः। ॐ अमितविक्रमाय नमः। ॐ ब्रह्मपुच्छाय नमः। ॐ परब्रह्मपुच्छाय नमः। ॐ रामेष्टकारकाय नमः। ॐ सुग्रीवादियुताय नमः। ॐ ज्ञानिने नमः। ॐ वानराय नमः। ॐ वानरेश्वराय नमः। ॐ कल्पस्थायिने नमः। ॐ विरञ्चीविने नमः। ॐ तपनाय नमः। ॐ सदाशिवाय नमः। ॐ सन्नतये नमः। ॐ सद्गतये नमः। ॐ भुक्तिमुक्तिदाय नमः। ॐ कीर्तिदायकाय नमः। ॐ कीर्तये नमः। ॐ कीर्तिप्रदाय नमः। ॐ समुद्राय नमः। ॐ श्रीपदाय नमः। ॐ शिवाय नमः। ॐ भक्तोदयाय नमः। ॐ भक्तगम्याय नमः। ॐ भक्तभाग्यप्रदायकाय नमः। ॐ उदधिक्रमणाय नमः। ॐ देवाय नमः। ॐ संसारभयनाशनाय नमः। ॐ वार्धिर्बन्धनकृते नमः। ॐ विश्वजेत्रे नमः। ॐ विश्वप्रतिष्ठाय नमः। ॐ लङ्कारये नमः। ॐ कालपुरुषाय नमः। ॐ लङ्केशग्रहभञ्जनाय नमः। ॐ भूतावासाय नमः। ॐ वासुदेवाय नमः। ॐ वसवे नमः। ॐ त्रिभुवनेश्वराय नमः। ॐ श्रीरामरूपाय नमः। ॐ कृष्णाय नमः। ॐ लङ्काप्रसादभञ्जकाय नमः। ॐ कृष्णाय नमः। ॐ कृष्णस्तुताय नमः। ॐ शान्ताय नमः। ॐ शान्तिदाय नमः। ॐ विश्वपावनाय नमः। ॐ विश्वभोक्त्रे नमः। ॐ मारघ्नाय नमः। ॐ ब्रह्मचारिणे नमः। ॐ जितेन्द्रियाय नमः। ॐ ऊर्ध्वगाय नमः। ॐ लाङ्गुलिने नमः। ॐ मालिने नमः। ॐ लाङ्गूलाहतारक्षाय नमः। ॐ समीरतनुजाय नमः। ॐ वीराय नमः। ॐ वीरताराय नमः। ॐ जयप्रदाय नमः। ॐ जन्ममङ्गलदाय नमः। ॐ पुण्याय नमः। ॐ पुण्यश्रवणकीर्तनाय नमः। ॐ पुण्यकीर्तये नमः। पुण्यगतये नमः। ॐ जगत्पावनपावनाय नमः। ॐ देवेशाय नमः। ॐ जितमाराय नमः। ॐ रामभक्तिविधायकाय नमः। ॐ ध्यात्रे नमः। ॐ ध्येयाय नमः। ॐ लयाय नमः। ॐ साक्षिणे नमः। ॐ चेतसे नमः। ॐ चैतन्यविग्रहाय नमः। ॐ ज्ञानदाय नमः। ॐ प्राणदाय नमः। ॐ प्राणाय नमः। ॐ जगत्प्राणाय नमः। ॐ समीरणाय नमः। ॐ विभीषणप्रियाय नमः। ॐ सूराय नमः। ॐ पिप्पलाश्रयसिद्धाय नमः। ॐ सिद्धाय नमः। ॐ सिद्धाश्रयाय नमः। ॐ कालाय नमः। ॐ महोक्षाय नमः। ॐ कालाजान्तकाय नमः। ॐ लङ्केशनिधनाय नमः। ॐ स्थायिने नमः।